इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः झाः। आदौ मुख्याः वार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः रूसदेशस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्यनेन सह समवेतः। शीर्षसम्मेलनानां द्विपक्षीय सम्बन्धानां च अभवत् गहनं मन्थनम्। बेजिंग नगरं सम्प्राप्तः अजित डोभालः सीमाप्रकरणे 25तमस्य उच्चस्तरीय विशेष प्रतिनिधि उपवेशनस्य नेतृत्वं करिष्यति। वैश्विक वाणिज्ये भारतस्य सुदृढ पदक्षेपः। अर्थव्यवस्थायाः प्रतिनिधित्वं कुर्वद्भिः राष्ट्रैः सह मुक्तव्यापारसन्धेः वार्ता प्रचलति इति पीयूष गोयलस्य उद्घोषणा। झारखण्ड लोकसेवा परीक्षा विवादः। परीक्षा अनियमिततानां निष्पक्ष सीबीआई अन्वेषणाय उच्चतमन्यायालयस्य पीठेन केन्द्रसर्वकारतः झारखण्ड शासनाच्च आहूतं प्रत्युत्तरम्। अपि च कोलंबो क्रिकेट निकष स्पर्धायाः द्वितीयदिवसे श्रीलंका दलं विरुध्य भारतेन स्वकीये प्रथमपर्याये 9 क्रीडकानां हानौ 3,500 धावनाङ्काः समासादिताः। अथ वार्ताः विशदीकृत्य। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य क्रेमलिन भवने रूसस्य राष्ट्रपतिना व्लादिमीर पुतिन इत्यमुना सह सौहार्दमेलनम् अकरोत्। अस्मिन् प्रतिनिधिमण्डले रूसदेशे भारतीय राजदूतः विनय कुमारः अथ संयुक्तसचिवः मयंक सिंहः अपि उपस्थितौ आस्ताम्। उपवेशने तावत् द्विपक्षीय व्यापारः, आर्थिक सहयोगः सहैव आगामी उच्चस्तरीय शिखर सम्मेलनानि इति विषयेषु मुख्यतया चर्चा समजायत। अत्रावसरे सम्भाषमानः डॉक्टर जयशंकरः भारत रूस देशयोः सुदृढां वर्धमानां च सहभागितां प्रतिपादितवान्। सः प्रधानमन्त्रिणः नरेन्द्रमोदिनः शुभकामनाः राष्ट्रपति पुतिन इत्यस्मै समर्पयत्। तस्य व्यक्तिगत सन्देशं च तस्मै निवेदितवान्। विदेशमन्त्रिणा प्रतिपादितं यत् व्यापार, ऊर्जा, उर्वरक, आणविक क्षेत्रेषु उभयोः देशयोः सहयोगः अत्यधिकं प्रवृद्धः वर्तते। सः असूचयत् यत् प्रधानमन्त्री मोदी एससीओ शिखर सम्मेलने राष्ट्रपतिना पुतिन इत्यनेन सह मेलनाय अथ ब्रिक शिखर सम्मेलनार्थं तस्य भारत आगमने स्वागतं कर्तुम् उत्सुको वर्तते। इतः प्राक्तन दिवसे विदेशमन्त्री रूसदेशस्य प्रथम उपप्रधानमन्त्रिणा डेनिस मन्तुरोव इत्यमुना सह व्यापार, आर्थिक, वैज्ञानिक, प्रौद्योगिक, सांस्कृतिक सहयोगाय भारत रूस अन्तर सर्वकारीय आयोगस्य सहाध्यक्षताम् अकरोत्। तत्र डॉक्टर जयशंकरः अवोचत् यत् भारत रूस सम्बन्धाः निरन्तरं स्वकीयां दृढताम्, अनुकूलन क्षमतां च प्रदर्शितवन्तः। विदेशमन्त्री स्वकीय रूस समकक्ष्येन सर्गेई लावरोव इत्यमुना सह अपि क्षेत्रीय वैश्विक विषयेषु विचार विनिमयं करिष्यति। भारतस्य राष्ट्रिय सुरक्षा परामर्शकः अजित डोभालः अद्य द्विदिवसीय चीन यात्रायै बेजिंग नगरं सम्प्राप्तवान्। अत्रावसरे डॉक्टर डोभालः स्वकीय चीन समकक्षेन विदेशमन्त्रिणा च वांग यी इत्यमुना सह सीमा विषये आयोज्यमानस्य द्वयोः देशयोः 25तमस्य विशेष प्रतिनिधिवार्तासत्रस्य सहाध्यक्षतां विधास्यति। चीन विदेश मन्त्रालयस्य प्रवक्ता लीन जियान अद्य वार्ताहर सम्मेलने न्यवेदयत् यत् श्री डोभालः श्री वांग इत्यसौ च सीमा विवादं समेत्य द्विपक्षीय, क्षेत्रीय अथ अन्ताराष्ट्रिय सम्बन्धेषु गभीरं विचार विमर्शं करिष्यतः। 20अधिक-2000तमे वर्षे गलवान उपत्यकायां संघर्षानन्तरं पूर्व लद्दाख क्षेत्रे दीर्घकालिक सैन्यचिन्ताकारणात् भारत चीन सम्बन्धेषु महती कटुता समागता आसीत्। किन्तु उभौ पक्षौ सम्बन्धेषु स्थिरताम् आनेतुम् अविरतं प्रयासम् अकुरुताम्।
400,300 किलोमीटर दीर्घतमस्य भारत चीन सीमा विवादस्य समग्रावबोधाय 3,200 वर्षे एषा विशेष प्रतिनिधि व्यवस्था आरब्धा। अस्मात् उपवेशनात् प्राक् भारतस्य विदेशमन्त्री शनिवासरे पुनरुक्तवान् यत् सीमाक्षेत्रेषु शान्तिः स्थिरता च चीनदेशेन सह उत्तमाय सम्बन्धाय अनिवार्या वर्तते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः जापानदेशस्य 4 दिवसीय प्रवासे वर्तते। तत्र व्यापार समवायम् उद्दिश्य तेन प्रोदीरितं यत् भारतं $15 ट्रिलियन परिमितस्य जीडीपी सम्पदः प्रतिनिधित्वं कुर्वद्भिः विविध राष्ट्रैः सह वाणिज्य वार्तां विधत्ते। अस्माकं देशस्य मुक्तव्यापार सन्धिः जगद् व्यापारस्य 75% भागं परिपूरयिष्यन्ति इति उक्तम्। भारतस्य उच्चतमन्यायालयेन झारखण्ड राज्यस्य संयुक्त नागरिक सेवा परीक्षायां सञ्जातानाम् अनियमिततानां सीबीआई दलेन निष्पक्ष विशोधनाय याचिकां स्वीकृत्य केन्द्र राज्य शासनाभ्यां सूचनापत्रं प्रेषितम्। मुख्य न्यायाधिपतेः सूर्यकान्तस्य न्यायपीठेन झारखण्ड लोक सेवा आयोगाय अपि निर्देशो प्रदत्तः। उच्च न्यायालयः पूर्वमेव परीक्षा निरस्तीकरणस्य निर्णयं स्थगितवान्। उज्जैन्यां श्रावणमासस्य अन्तिम सोमवासरे भगवान् महाकालः पञ्चामृतेन अभिषिक्तः भस्मना च समलङ्कृतः। मन्दिरद्वाराणि ब्रह्ममुहूर्ते 2:30 उद्घाटितानि। अद्य सायंकाले मन्दिरात् प्रस्थिता शोभायात्रा रामघाटं यावत् यास्यति, यत्र क्षिप्रानद्याः पावनजलेन भगवतः चन्द्रमौलेश्वरस्य विशेष अर्चनं विधास्यते। केन्द्रीय खाद्य प्रसंस्करण मन्त्री चिराग पासवानः अद्य नवदेहल्यां सम्मेलनं सम्बोध्य प्रावोचत् यत् पीएमएफएमई योजना माध्यमेन 2 लक्षाधिकेभ्यः सूक्ष्म खाद्य उद्यमिभ्यः अभ्युदयः साध्यते। तेन प्रकटीकृतं यत् अस्याः योजनायाः फलम् आसाद्य 10 लाख जनाः साक्षात् वृत्तिम् अवाप्नुवन्। एषा योजना उद्यमिता क्षेत्रे महिलानां सहभागितामपि संवर्धयति। पीएमएफएमई की हमारी स्कीम, जिसके माध्यम से हम लोग यंग फर्स्ट टाइम एंटरप्रेन्योर्स को बढ़ावा देने का काम करते हैं, जो संभवतः अपनी छोटे प्रोड्यूस को प्रोडक्ट में बदलकर उसमें वैल्यू ऐड कर राष्ट्रीय अंतर्राष्ट्रीय बाजारों तक उनको हम लोग लेकर जाने में उनकी सहायता करते हैं। लखनऊ नगरे समानुष्ठिते 18 ब्रिक्स अकादमिक अधिवेशने विदेशकार्य सचिवः सुधाकर दलेला अब्रवीत् यत् भारतस्य ब्रिक्स अध्यक्षता मानवता प्रथमम् इति मौलिकसूत्रे प्रतिष्ठिता वर्तते। तेन प्रकटीकृतं यत् अयं संघः नवोन्मेषं सहयोगं च प्रवर्धयितुं यतते। अस्याः प्रक्रियायाः भागत्वेन राष्ट्रस्य 30 नगरेषु 400 सम्मेलनानि निर्व्यूढानि सन्ति। भारतीय ऋतुविज्ञानाधिकारिभिः श्वः यावत् छत्तीसगढ़, बिहार, ओडिशा प्रान्तेषु अतिपर्जन्यस्य पूर्वानुमानं प्रकटय्य नारङ्गवर्णीया सञ्चेतना प्रख्यापिता। अपि च देहल्यां झारखण्डे कर्णाटक केरलयोः तटीय प्रदेशेषु च मध्यमा तीव्रा वा वृष्टिः संभाविता। देहली विमानपत्तने तु मन्द दृश्यात्मकत्वात् 14 वायुयानानां गतिः अन्यत्र मोचिता। यात्रिभ्यश्च सूचना सम्पर्काय उपदेशो प्रदत्तः। संयुक्तराष्ट्रसंघस्य मरुस्थलीकरण प्रतिरोध परिषदि भारतस्य प्रतिनिधित्वं कुर्वन् केन्द्रीय पर्यावरण मन्त्री भूपेन्द्र यादवः प्रावोचत् यत् भूमेः और्वर्यरक्षणं न तु केवलं व्ययमात्रम् अपितु भावी सन्ततेः जीवन धारणाय अत्यावश्यकं वर्तते। इति वार्ताः।